భవభయనాశ భవధీష భువి భక్త పోష భువనేశ పాడి రాగం రచన మరియు గానం శ్రీరంగ శ్రీనివాస్ రెండు ఐదు వందల తొంభై ఆరవ సంకీర్తనం ఓ शा भव भयनाशा भवयनाशा भवधीशं भुवि भक्तपोष भुवनेश भव भयनाशा भवधीशं भव विभक्तपोष भुवनेशा भवभयनाशा भवयनाशा भवधीशा सनपति सनपतिधर्माभि कृतधर्ममती धर्माधिकरणधर्मासनपति धर्माधिकृतधर्ममती धर्मसंहिताधार धर्मकृति धर्मज्ञ बुध धर्मगति धर्मसंहिताधार धर्मकृति धर्मज्ञपि बुध धर्मगति भवभयनाशा भवदेशम् भवभयनाशा भयनाशा भवधीषं भूमिभक्तपोष भुवनीशा भवभयनाशा भयनाशा भवभयनाशा भव भवाब्दिपोता भवानी भ्राता भवादृशा विन भवनेता भवाब् दिपोता भवानी भ्रात भवादृशा विन भवनेता भवेशवरदित भविकविधात् भवनाशीतडभुवि भवशं भवभयनाश भवदीशं भुवि भक्तपोषा भुवनेश भवदीशं भयनाश भवश भव नित्यनिर्मलोचित् नित्यप्रकाश नृत्यगान प्रिय नगधीश नित्य निर्मलौचित्यप्रकाश नृत्यगान प्रिय नगधीश बलेश स्तुत्यजनोद्धर जगधीषा सत्यमर्गशिल बलेश स्तुत्यजनोद्धर भवष भवधीषं भव भवधीशं धूमि भक्तपोषा भुवनेश भव भवधीशं भवभयनाशा भुविधीशं धूमि भक्तपोषा भुवनेश भव भवधीशं भवभयनाशा भयनाशा भवधीशं